अधुना अहम् प्राणानन्दः जगतः हिताय सर्वजनहिताय सर्वजीवहिताय मीनाक्षिपञ्चरत्नम् इति स्तुतिं यत् शङ्कराचार्यविरचितमस्ति तामेव प्रस्तौमि। उद्यतभानुसहस्रकोटिसदृशां केयूरहरज्ज्वलां बिम्बोष्ठीं स्मितदन्तपङ्क्तिरुचिरां पीताम्बरालङ्कृतां विष्णुब्रह्मसुरेन्द्रसेवितपदां तत्त्वस्वरूपां शिवां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवाराङ्निधिम्। मुक्ताहारलसत्कीटरुचिराङ्पूर्णेन्द्रुवक्त्रप्रभां सिञ्जन्नुपुरकिङ्किणीं मणिधरां पद्मप्रभाभासुरां सर्वाभीष्टफलप्रदां गिरिसुतां वाणीरमासेवितां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवाराङ्निधिम्। श्रीविद्यां शिववामभागनिलयां ह्रिङ्कारमन्त्रोज्ज्वलां श्रीचक्राङ्कितबिन्दुमध्यवसतिं श्रीमत्सभानायिकां श्रीमत्षण्मुखविघ्नराजजननीं श्रीमज्जगन्मोहिनीं मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवाराङ्निधिम्। श्रीमत्सुन्दरनायिकां भयहरां ज्ञानप्रदां निर्मलां श्यामाभङ्कमलासनार्चितपदां नारायणस्यानुजां वीणावेणुमृदङ्गवाद्यरसिकां नानाविधामम्बिकां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवाराङ्निधिम्। नानायोगिमुनीन्द्रहित्सुवसतिं नानार्थसिद्धिप्रदां नानापुष्पविराजिताङ्घ्रियुगलं नारायणेनार्चितां नादब्रह्ममयीं परात्मरपरां नानार्थतत्त्वात्मिकां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवाराङ्निधिम्। मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवाराङ्निधिम्।